भावना विश्वा यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अधर्मस्य, तदात्मानम् सृजाम्यहम् परित्राणाय साधूना विनाशायच च दुष्कृता धर्म संस्था संभवा युगे जय श्री कृष्ण वसुदेवसुतन्देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुं श्रीकृष्णो वन्दे जगद्गुरुम् ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ चतुर्थोऽध्यायः श्रीभगवानुवाच इमं विवश्वते योगं प्रोक्तवानहमव्ययम् विवश्वान्वनवे प्राह मनुरिक्ष्वा ब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः महता योगो नष्ट परन्तप स एवायं मया तेद्योगप्रोक्तः पुरात्तनः भक्तोऽस्मि सखा चेति

जन्मा तव चाजुन त्य वेद सर्वाणी नए थ परज वे वेयात्मा भूता सन्कृति स्वामिष्ठा संभवाम्यात्मया यदा यदा हि ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय संभवामि युगे युगे जन्म च मे दिव्यं ये वै यो व्यक्ति तत्व त्यक्त पुनर्जन्म नईति मातिशर्जुन भय क्रोधा मन्मया मश्रिता बहुवोध ज्ञान तपसा पुता मद भाव ये यथा मां प्रपद्यन्ते तां तथाiv भजाम्यहं ममय मम वार्ता अनुवर्तन्ते मनुष्याः पार्थ सर्वशः

न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मा योभिजानाति कर्मभिर्न स वध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात्त्वं पूर्वैः कृतम् किं कर्म किम कर्मेति कवयोऽप्यत्र मोहिताः तत्य कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुवात् कर्मणो ह्यपि बोद्धव्यं बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्य कर्म्यकर्मय पश्य अकर्मण चर्म सबुद्धिमानुष्यु संयुक्त कृत्न कर्म कृ ये सारंभा काम संकल्पवर्जिता जानादकर्माण तमाहुपंडितुध त्यक्त्वा कर्मफलासङ्गन् नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः नि निराशीर्यतचित्तात्मा त्यक्तसर्वपरिग्रहः शारीरम् केवलम् कर्म कुर्वन्नाप्नोति किल्विषम् यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रम् प्रविलीयते ब्रह्मार्पणं ब्रह्म हविर्ब्रह्माग्नौ ब्रह्मणावुतं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्मसमाधिना दैवमेवापरे यज्ञै योगिना पर्युपासते यज्ञै यज्ञ नैवोपजुह्वति ोत्रा दीनिन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन्विषयानन्ये इन्द्रियाग्निषु जुह्वति सर्वाणिन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञान यज्ञास्त यतय संसिता संसिता व्रता अपाने जुहति प्राणम प्राणे पानं तथा परे प्राणापान गति रुद्वा प्राणायाम परायणा अपरे नियताहारा प्राणान्प्राणेषु जुह्वति सर्वेऽप्यतियज्ञो यज्ञक्षपितकल्मषाः यज्ञसृष्टामृतभुजो यान्ति ब्रह्मसनातनं नायल्लोकोऽस्त्यज्ञस्य कुतोऽन्यः कुरु सत्तम एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एवञ्ज्ञात्वा विमोक्षसे श्रेयान्द्रव्यमया यज्ञान् ज्ञानयजः परन्तप सर्वं कर्माखिलम् प्रार्थज्ञाने परिसमाप्यते तद्दि प्रणिपातेन परिप्रश्नेन सेवया उपदक्ष ते ज्ञान जाने न स्तर्शिन यज्ञवा पुनर्मोहिश पांडव ये भूतान्यशेषेण द्रक्षस्यात्मि अपि चेदसि पापेभ्य सर्वेभ्य पापकृतमः सर्वं ज्ञानप्लवे नैव बृजिनं शंतरिष्यसि याथैधां सि शमिद्धोग्निः भस्मसात् कुरुते अर्जुन कुरु तथा न हि ज्ञानेन सदृशम् अपवित्रमिह विद्यते तत् स्वयं योगसंसिद्धः काले नात्मनि विन्दति श्रद्धावाल्लभते जानन् तत्परसंयतेन्द्रियः ज्ञानौ लब्धा परां शान्तिम् अचिरेणाधिगच्छति अज्ञश्चाश्रद्धधानश्च आज्या, संशयात्मा विनश्यति नायल्लोकोऽस्ति न ना परो न पर न सुखं संशयात्मना योगसन्न्यस्तकर्माणै जानसै

तस्माजानशसंभु ओम तत्सदिति श्रीमद् भगवद् गीतासु उपनिषत्सु ब्रह्म विद्यायै योग श्री कृष्णार्जुन संवादे ज्ञान कर्म संन्यास योगो नाम चतुर्थो अध्यायः ओम श्री कृष्णार्पणमस्तु जय श्री कृष्ण योगेशं सच्चिदानन्दं वासुदेवं व्रजप्रियं धर्मसंस्थापकं वीरं कृष्णो वन्दे जगद्गुरुं श्रीकृष्णो वन्दे जगद्गुरुं श्री श्रीकृष्ण श्री गुरु श्रीगुरुचरण सरोजर ज मुकुरु सुधारी वरणौ रघुवर विमलजसु जोदाय तनु जानिके सुमिरौ पवन कुमार बलबुधि मोहि हरहु कलेस विकार। जय हनुमान ज्ञान सागर जय कपि सती मुलो कौजागर रामदूत अतुलित बलधामा अंजनी पुत्र पवन नामा महावीर विक्रम बजरंगी कुमति निवार सुमति के संगी कंचन भरन विराज बेसा, कानन, कुंडल कुंचित केसा हाथ वज्र ध्वजा विराजे कांधे मूज जने साजे शंकर सुवन केसरी नंदन तेज प्रताप महाजगवंदन विद्यावान कुनी अति चातुर राम का प्रभु चरित्र सुनिवे को रसिया राम लखन सीता बसिया सूक्ष्म सी दिखावा विकट रूप धरि लंक जरावा भीम रूप धरि असुर संहारे राम चंद्र के काज सवारे लाय सजीवन लखन जियाए श्री रघुबीर हर शि लाए रघुपति की नी बहुत बड़ाई तुम मम सम भाई सहस बदन तुम रोजस गावे अस कही श्रीपति कंठ लगावे सन का दिक ब्रह्मादि मुनि सा नारद सारद सहित अहिसा जम कुबेर दिख पाल जहाँते कभी को विद कहाँ ते उपकार ही की नाराम मिलाय राजपद मंत्र विभीषण माना लंकेश्वर है सब जग जाना जुग सहस्र जो जन पर भानु लीता मधुर फल जानू प्रभु मुद्रिका जल दिलांगी गए अचरज नाही दुर्गम काज जगत के जेते सुगम अनुग्रह तुम्हारे देते राम दुआरे तुम रखवारे भूतन आज्ञा बिनु पैसारे सब सुख लह तुम्हारी सरना तुम तुम्हार रक्षक काहू को डरना आपन तेज संभारो आपे तीनों लोग हाँकते कांपे भूत पिशाच निकट नहीं आवे महा वीरा जपत निरंतर हनुमत वीरा संकट ते हनुमान छुड़ावे मन क्रम वचन ध्यान जो लावे सब पर राम तपस्वी राजा दिन के काज सकल तुम साजा और मनोरथ जो कोई लावे सोई अमित जीवन फल पावे चारों जुग पर ताप तुम्हारा है पर सिद्ध जगत उजियारा साधु संत के तुम रखवारे असुर निकंदन अष्ट सिद्धि नौ निधि के दाता असवर दीन जानकी माता राम रसायन तुम्हारे पासा सदार हो रघुपति के दासा तुम्हारे भजन राम को पावे जनम के दुख बिसरावे अंतकाल अंत काल पर पुर जाई जहाँ जन्म हरि भक्त कहाई और देवता चित्तन धरई हनुमत से सर्व सुख करई संकट कटे मिटे सब पीरा जो सुमिरे हनुमत बल बीरा जय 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 हनुमान गोसाई कृपा कर की नाई जो सतबार पाठ कर कोई झूठ ही बंदी महासुख होई जो यह पढ़े हनुमान चलीसा, होय सिद्धि साखी गौरीसा तुलसीदास सदा चेरा की नाथ हृदय महडेरा पवन तनय संकट मंगल रूप, राम रामलखन सीता सहित हृदय वसु सुर भूप सियावर रामचन्द्र की जय पवन सुत हनुमान की जय उमापति महादेव की जय